भैरवः पूर्णरूपो हि शङ्करस्य परात्मनः। मूढास्ते वै न जानन्ति मोहिता शिवमाया। ॐ शं नं गं कं शङ्खं महाकालभैरवाय नमः। ॐ श्रीभैरव्यै ॐ मं महाभैरव्यै। ॐ सिंहभैरव्यै ॐ धूधूम्रूम्रभैरव्यै। ॐ भीमभैरव्यै ॐ उन्मत्तभैरव्यै। ॐ वशीकरणभैरव्यै। ॐ मोहनभैरव्यै। असिताङ्गोरुरुश्चण्डः क्रोधश्चोन्मत्तभैरवः। कपालिभीषणश्चैव संहारश्चाष्टभैरवम्। हसिताङ्गभैरवध्यानम्। रक्तज्वालजटाधरं शशियुतं रक्ताङ्गतेजोमयम्। हस्ते शूलकपालपाशडमरुं लोकस्य रक्षाकरम्। निर्वाणं शुनवाहनं त्रिनयनमानन्दकोलाहलम्। वन्दे भूतपिशाचनाथ वटुकं क्षेत्रस्य पालं शिवम्। रुरुभैरवध्यानम्। निर्वाणं निर्विकल्पं निरूपजमलं निर्विकारं क्षकारम्। हुङ्कारं वज्रदंष्टं हुत्वहनयनं रौद्रमुन्मत्तभावं। भट्कारं भक्तनागं भ्रुकुटितमुखं भैरवं शूलपाणिं। वन्दे खड्गं कपालं डमरुकसहितं क्षेत्रपालं नमामि। चण्डभैरवध्यानम्। बिभ्राणं शुभ्रवर्णं द्विगुणदशभुजं पञ्चवक्त्रं त्रिनेत्रं दानं छत्रेन्दुहस्तं। रजतहिममृतं शङ्खभेषस्य चापं शूलं खड्गं च बाणं डमरुकसिकतावञ्चिमालोक्यमालां सर्वाभितिं च दोर्भिं भुजत्किरीटं भैरवं सर्वसिद्धिं। क्रोधभैरवध्यानम्। उद्यद्भास्कररूपनिभं त्रिनयनं रक्ताङ्गरागाम्बुजं। भस्माद्यं वरदं कपालमभयं शूलं दधानं करे। नीलग्रीवमुदारभूषणशतं शन्तेषु मूढोज्ज्वलम्। बन्धुकारुणवास अस्तमभयं देवं सदा भावयेत्। उन्मत्तभैरवध्यानम्। एकं खट्वाङ्गहस्तं पुनरपि भुजगं पाशमेकं त्रिशूलं। कपालं खड्गहस्तं डमरुकसहितं वामहस्ते पिनाकं। चन्द्रार्कं केतुमालां विकृतिसुकृतिनं सर्वयज्ञोपवीतं। कालं कालान्तकारं मम भयहरं क्षेत्रपालं नमामि। कपालभैरवध्यानम्। वन्दे पालं स्फटिकसदृशं कुम्भलोल्लासिवक्त्रम्। दिव्याकल्पैफणिमणिमयै किङ्किणीनूपुरन। दिव्याकारं विशदवदनं सुप्रसन्नं द्विनेत्रं। हस्ताद्यां वा दधानां त्रिशिवमणिभयं वक्रदण्डौ कपालम्। भीषणभैरवध्यानम्। त्रिनेत्रं रक्तवर्णं च सर्वाभरणभूषितम्। कपालं शूलहस्तं च वरदाभयपाणिनम्। सव्ये शूलधरं भीमं खट्वाङ्गं वामकेशवं। रक्तवस्त्रपरिधानं रक्तमाल्यानुलेपनं। नीलग्रीवं च सौम्यं च सर्वाभरणभूषितं। नीलमेघसमाख्यां कूर्चकेशं त्रिनेत्रकम्। नागभूषं च रौद्रं च शिरोमाला विभूषितं। नूपुरस्वनपातं च सर्पयज्ञोपवीतिनं। किङ्किणीमालिकाभूषं भीमरूपं भयावहम्। संहारभैरवध्यानम्। एकवक्त्रं त्रिनेत्रं च हस्त्योद्वादशं तथा डमरुं चाङ्कुशं बाणं खड्गं शूलं भयान्वितम्। धनुर्बाणकपालं च गताग्निं वरदं तथा वामसव्ये तु पार्श्वेन आयुधानां विधं तथा। नीलमेघस्वरूपं तु नीलवस्त्रोत्तरीयकं। कस्तूर्यादिनिलेपं च श्वेतगन्धाक्षतं तथा। श्वेतार्कपुष्पमालां च त्रिकोट्यङ्गनसेवितां। सर्वालङ्कारसंयुक्तां संहारं च प्रकीर्तितम्। इति श्रीभैरवस्तुति निरुद्रकुरुते इति अष्टभैरवध्यानस्तोत्रं सम्पूर्णम्।
अष्टभैरव ध्यान स्तोत्र। भैरवः पूर्णरूपो हि शङ्करस्य परात्मनः। मूढास्ते वै न जानन्ति मोहिता शिवमाया। ॐ हं शं नं गं गं शङ्खं महाकालभैरवाय नमः। ॐ श्रीभैरव्यै ॐ मं महाभैरव्यै। ॐ सिंहभैरव्यै ॐ धूधूम्रूम्रभैरव्यै। ॐ भीमभैरव्यै ॐ उन्मत्तभैरव्यै। ॐ वं वशीकरणभैरव्यै। ॐ मोहनभैरव्यै। असिताङ्गोरुरुश्चण्डः क्रोधश्चोन्मत्तभैरवः। कपालिभीषणश्चैव संहारश्चाष्टभैरवम्। हसिताङ्गभैरवध्यानम्। रक्तज्वालजटाधरं शशियुतं रक्ताङ्गतेजोमयम्। हस्ते शूलकपालपाशडमरुं लोकस्य रक्षाकरम्। निर्वाणं शुनवाहनं त्रिनयनमानन्दकोलाहलम्। वन्दे भूतपिशाचनाथ वटुकं क्षेत्रस्य पालं शिवम्। रुरुभैरवध्यानम्। निर्वाणं निर्विकल्पं निरूपजमलं निर्विकारं क्षकारम्। हुङ्कारं वज्रदंष्टं हुत्वहनयनं रौद्रमुन्मत्तभावं। भट्कारं भक्तनागं भ्रुकुटितमुखं भैरवं शूलपाणिं। वन्दे खड्गं कपालं डमरुकसहितं क्षेत्रपालं नमामि। चण्डभैरवध्यानम्। बिभ्राणं शुभ्रवर्णं द्विगुणदशभुजं पञ्चवक्त्रं त्रिनेत्रं दानं छत्रेन्दुहस्तं रजतहिममृतं शङ्खभेषस्य चापं। शूलं खड्गं च बाणं डमरुकसिकतावञ्चिमालोक्यमालां सर्वाभितिं च दोर्भिं भुजत्किरीटं भैरवं सर्वसिद्धिं। क्रोधभैरवध्यानम्। उद्यद्भास्कररूपनिभं त्रिनयनं रक्ताङ्गरागाम्बुजं। भस्माद्यं वरदं कपालमभयं शूलं दधानं करे। नीलग्रीवमुदारभूषणशतं शन्तेषु मूढोज्ज्वलं। बन्धुकारुणवास अस्तमभयं देवं सदा भावयेत्। उन्मत्तभैरवध्यानम्। एकं खट्वाङ्गहस्तं पुनरतिभुजगं पाशमेकं त्रिशूलं। कपालं खड्गहस्तं डमरुकसहितं वामहस्ते पिनाकं। चन्द्रार्कं केतुमालां विकृतिसुकृतिनं सर्वयज्ञोपवीतं। कालं कालान्तकारं मम भयहरं क्षेत्रपालं नमामि। कपालभैरवध्यानम्। वन्दे पालं स्फटिकसदृशं कुम्भलोल्लासिवक्त्रम्। दिव्याकल्पैफणिमणिमयै किङ्किणीनूपुरन। दिव्याकारं विशदवदनं सुप्रसन्नं द्विनेत्रं। हस्ताद्यां वा दधानां त्रिशिवमणिभयं वक्रदण्डौ कपालम्। भीषणभैरवध्यानम्। त्रिनेत्रं रक्तवर्णं च सर्वाभरणभूषितम्। कपालं शूलहस्तं च वरदाभयपाणिनम्। सव्ये शूलधरं भीमं खट्वाङ्गं वामकेशवं। रक्तवस्त्रपरिधानं रक्तमाल्यानुलेपनं। नीलग्रीवं च सौम्यं च सर्वाभरणभूषितं। नीलमेघसमाख्यां कूर्चकेशं त्रिनेत्रकम्। नागभूषं च रौद्रं च शिरोमाला विभूषितं। नूपुरस्वनपातं च सर्पयज्ञोपवीतिनं। किङ्किणीमालिकाभूषं भीमरूपं भयावहम्। संहारभैरवध्यानम्। एकवक्त्रं त्रिनेत्रं च हस्त्यो द्वादशं तथा डमरुं चाङ्कुशं बाणं खड्गं शूलं भयान्वितम्। धनुर्बाणकपालं च गदाग्निं वरदं तथा। वामसव्ये तु पार्श्वेन आयुधानां विधं तथा।
नीलमेघस्वरूपं तु नीलवस्त्रोत्तरीयकं कस्तूर्यादिनिलेपं च श्वेतगन्धाक्षतं तथा श्वेतार्कपुष्पमालां च त्रिकोट्यङ्गनसेवितां सर्वालङ्कारसंयुक्तां संहारं च प्रकीर्तितम् इति श्रीभैरवस्तुति निरुद्र कुरुते इति अष्टभैरव ध्यानस्तोत्रं सम्पूर्णम्। अष्टभैरव ध्यान स्तोत्र। भैरवः पूर्णरूपो हि शङ्करस्य परात्मनः मूढास्ते वै न जानन्ति मोहिता शिवमाया। ॐ शं नं गं कं शङ्खं महाकालभैरवाय नमः। ॐ श्री भैरव्यै ॐ मं महाभैरव्यै ॐ सिंह सिंह भैरव्यै ॐ धूधुं भैरव्यै ॐ भीम भैरव्यै ॐ उन्मत्त भैरव्यै ॐ वशीकरण भैरव्यै ॐ मोहन भैरव्यै असिताङ्गोरुरुश्चण्डः क्रोधश्चोन्मत्त भैरवः कपालिभीषणश्चैव संहारश्चाष्टभैरवम्। असिताङ्ग ध्यानम् रक्तज्वालजटाधरं शशियुतं रक्ताङ्गतेजोमयम् अस्ते शूलकपालपाषडमरुं लोकस्य रक्षाकरं निर्वाणं शुनवाहनं त्रिनयनमानन्दकोलाहलं वन्दे भूतपिशाचनाथ वटुकं क्षेत्रस्य पालं शिवं। रुरुभैरव ध्यानम् निर्वाणं निर्विकल्पं निरूपजमलं निर्विकारं षकारं हुंकारं वज्रदंष्टं हुत्वहनयनं रौद्रमुन्मत्तभावं भट्कारं भक्तनागं भ्रुकुटितमुखं भैरवं शूलपाणिं वन्दे खड्गं कपालं डमरुकसहितं क्षेत्रपालं नमामि। चण्डभैरव ध्यानम् बिभ्राणं शुभ्रवर्णं द्विगुणदशभुजं पञ्चवक्त्रं त्रिनेत्रं दानं छत्रेन्दुहस्तं रजतहिममृतं शङ्खभेषस्य चापं शूलं खड्गं च बाणं डमरुकसिकतावं चिमालोक्यमालां सर्वाभितिं च दोर्भिं भुजत्किरीटं भैरवं सर्वसिद्धिं। क्रोधभैरव ध्यानम् उद्यद्भास्कररूपनिभं त्रिनयनं रक्ताङ्गरागाम्बुजं भस्माद्यं वरदं कपालमभयं शूलं दधानं करे नीलग्रीवमुदारभूषणशतं शन्तेषु मूढोज्ज्वलं बन्धुकारुणवास अस्तमभयं देवं सदा भावयेत्। उन्मत्तभैरव ध्यानम् एकं खट्वाङ्गहस्तं पुनरपि भुजगं पाशमेकं त्रिशूलं कपालं खड्गहस्तं डमरुकसहितं वामहस्ते पिनाकं चन्द्रार्कं केतुमालां विकृतिसुकृतिनं सर्वयज्ञोपवीतं कालं कालान्तकारं मम भयहरं क्षेत्रपालं नमामि। कपालभैरव ध्यानम् वन्दे पालं स्फटिकसदृशं कुम्भलोल्लासिवक्त्रं दिव्याकल्पैफणिमणिमयै किङ्किणीनूपुरन दिव्याकारं विशदवदनं सुप्रसन्नं द्विनेत्रं हस्ताद्यां वा दधानां त्रिशिवमणिभयं वक्रदण्डौ कपालम्। भीषणभैरव ध्यानम् त्रिनेत्रं रक्तवर्णं च सर्वाभरणभूषितं कपालं शूलहस्तं च वरदाभयपाणिनं सव्ये शूलधरं भीमं खट्वाङ्गं वामकेशवं रक्तवस्त्रपरिधानं रक्तमाल्यानुलेपनं नीलग्रीवं च सौम्यं च सर्वाभरणभूषितं नीलमेघसमाख्यां कूर्चकेशं त्रिनेत्रकं नागभूषं च रौद्रं च शिरोमाला विभूषितं नूपुरस्वनपातं च सर्पयज्ञोपवीतिनं किङ्किणीमालिकाभूषं भीमरूपं भयावहं
संहार भैरव ध्यानम् एकवक्त्रं त्रिनेत्रं च हस्त्यो द्वादशं तथा तमरुं चाङ्कुशं बालं खड्गं शूलं भयान्वितं धनुर्बाणकपालं च गदाग्निं वरदं तथा वामसव्ये तु पार्श्वेन आयुधानां विधं तथा नीलमेघस्वरूपं तु नीलवस्त्रोत्तरीयकं कस्तूर्यादिनिलेपं च श्वेतगन्धाक्षतं तथा श्वेतार्कपुष्पमालां च त्रिकोट्यङ्गनसेवितां सर्वालङ्कारसंयुक्तां संहारं च प्रकीर्तितम् इति श्रीभैरवस्तुति निरुद्र कुरुते इति अष्टभैरव ध्यानस्तोत्रं सम्पूर्णम् अष्टभैरव ध्यान स्तोत्र। भैरवः पूर्णरूपो हि शङ्करस्य परात्मनः मूढास्ते वै न जानन्ति मोहिता शिवमाया। ॐ शं नं गं कं शङ्खं महाकालभैरवाय नमः। ॐ श्री भैरव्यै ॐ मं महाभैरव्यै ॐ सिं सिंहभैरव्यै ॐ धूधुं भृङ्गभैरव्यै ॐ भीमभैरव्यै ॐ उन्मत्तभैरव्यै ॐ वशीकरणभैरव्यै ॐ मोहनभैरव्यै असिताङ्गोरुरुश्चण्डः क्रोधश्चोन्मत्तभैरवः कपालिभीषणश्चैव संहारश्चाष्टभैरवम् हसिताङ्गभैरवध्यानम् रक्तज्वालजटाधरं शशियुतं रक्ताङ्गतेजोमयम् हस्ते शूलकपालपाशडमरुं लोकस्य रक्षाकरं निर्वाणं शुनवाहनं त्रिनयनमानन्दकोलाहलं वन्दे भूतपिशाचनाथ वटुकं क्षेत्रस्य पालं शिवं रुरुभैरवध्यानम् निर्वाणं निर्विकल्पं निरूपजमलं निर्विकारं क्षकारं हुङ्कारं वज्रदंष्टं हुत्वहनयनं रौद्रमुन्मत्तभावं भट्कारं भक्तनागं भ्रुकुटितमुखं भैरवं शूलपाणिं वन्दे खड्गं कपालं डमरुकसहितं क्षेत्रपालं नमामि चण्डभैरवध्यानम् विप्राणं शुभ्रवर्णं द्विगुणदशभुजं पञ्चवक्त्रं त्रिनेत्रं दानं छत्रेन्दुहस्तं रजतहिममृतं शङ्खभेषस्य चापं शूलं खड्गं च बाणं डमरुकसिकतावञ्चिमालोक्यमालां सर्वाभितिं च दोर्भिं भुजत्किरीटं भैरवं सर्वसिद्धिं क्रोधभैरवध्यानम् उद्यद्भास्कररूपनिभं त्रिनयनं रक्ताङ्गरागाम्बुजं भस्माद्यं वरदं कपालमभयं शूलं दधानं करे नीलग्रीवमुदारभूषणशतं शन्तेषु मूढोज्ज्वलं बन्धुकारुणवास अस्तमभयं देवं सदा भावयेत् उन्मत्तभैरवध्यानम् एकं खट्वाङ्गहस्तं पुनरपि भुजगं पाशमेकं त्रिशूलं कपालं खड्गहस्तं डमरुकसहितं वामहस्ते पिनाकं चन्द्रार्कं केतुमालां विकृतिसुकृतिनं सर्वयज्ञोपवीतं कालं कालान्तकारं मम भयहरं क्षेत्रपालं नमामि कपालभैरवध्यानम् वन्दे पालं स्फटिकसदृशं कुम्भलोल्लासिवक्त्रं दिव्याकल्पैफणिमणिमयै किङ्किणीनूपुरन दिव्याकारं विशदवदनं सुप्रसन्नं द्विनेत्रं हस्ताद्यां वा दधानां त्रिशिवमणिभयं वक्रदण्डौ कपालम् भीषणभैरवध्यानम् त्रिनेत्रं रक्तवर्णं च सर्वाभरणभूषितं कपालं शूलहस्तं च वरदाभयपाणिनम् सव्ये शूलधरं भीमं खट्वाङ्गं वामकेशवं रक्तवस्त्रपरिधानं रक्तमाल्यानुलेपनं नीलग्रीवं च सौम्यं च सर्वाभरणभूषितं नीलमेघसमाख्यां कूर्चकेशं त्रिनेत्रकम्
नागभूषं च रौद्रं च शिरोमाला विभूषितं नूपुरस्वनपातं च सर्पयज्ञोपवीतिनं किङ्किणीमालिकाभूषं भीमरूपं भयावहम् संहार भैरव ध्यानम् एकवक्त्रं त्रिनेत्रं च हस्त्यो द्वादशं तथा डमरुं चाङ्कुशं बाणं खड्गं शूलं भयान्वितं धनुर्बाणकपालं च गताग्निं वरदं तथा वामसव्ये पार्श्वेन आयुधानां विधं तथा नीलमेघस्वरूपं तु नीलवस्त्रोत्तरीयकं कस्तूर्यादिनिलेपं च श्वेतगन्धाक्षतं तथा श्वेतार्कपुष्पमालां च त्रिकोट्यङ्गनसेवितां सर्वालङ्कारसंयुक्तां संहारं च प्रकीर्तितम् इति श्रीभैरवस्तुति निरुद्रकुरुते इति अष्टभैरव ध्यानस्तोत्रं सम्पूर्णम् अष्टभैरव ध्यान स्तोत्र। भैरवः पूर्णरूपो हि शङ्करस्य परात्मनः मूढास्ते वै न जानन्ति मोहिता शिवमाया। ॐ शं नं गं कं शङ्खं महाकालभैरवाय नमः। ॐ श्री भैरव्यै ॐ मं महाभैरव्यै ॐ सिं सिंह भैरव्यै ॐ धूधुं रुङ्र भैरव्यै ॐ भीम भैरव्यै ॐ उन्मत्त भैरव्यै ॐ वशीकरण भैरव्यै ॐ मोहन भैरव्यै असिताङ्गोरुरुश्चण्डः क्रोधश्चोन्मत्त भैरवः कपालिभीषणश्चैव संहारश्चाष्टभैरवम् असिताङ्ग ध्यानम् रक्तज्वालजटाधरं शशियुतं रक्ताङ्गतेजोमयम् अस्ते शूलकपालपाशडमरुं लोकस्य रक्षाकरं निर्वाणं शुनवाहनं त्रिनयनमानन्दकोलाहलम् वन्दे भूतपिशाचनाथ वटुकं क्षेत्रस्य पालं शिवम् रुरुभैरव ध्यानम् निर्वाणं निर्विकल्पं निरूपजमलं निर्विकारं षकारं हुङ्कारं वज्रदंष्टं हुत्वहनयनं रौद्रमुन्मत्तभावं भट्कारं भक्तनागं भ्रुकुटितमुखं भैरवं शूलपाणिं वन्दे खड्गं कपालं डमरुकसहितं क्षेत्रपालं नमामि चण्डभैरव ध्यानम् विप्राणं शुभ्रवर्णं द्विगुणदशभुजं पञ्चवक्त्रं त्रिनेत्रं दानं छत्रेन्दुहस्तं रजतहिममृतं शङ्खभेषस्य चापं शूलं खड्गं च बाणं डमरुकसिकतावञ्चिमालोक्यमालां सर्वाभितिं च दोर्भिं भुजत्किरीटं भैरवं सर्वसिद्धिं क्रोधभैरव ध्यानम् उद्यद्भास्कररूपनिभं त्रिनयनं रक्ताङ्गरागाम्बुजं भस्माद्यं वरदं कपालमभयं शूलं दधानं करे नीलग्रीवमुदारभूषणशतं शन्तेषु मूढोज्ज्वलं बन्धुकारुणवास अस्तमभयं देवं सदा भावयेत् उन्मत्तभैरव ध्यानम् एकं खट्वाङ्गहस्तं पुनरतिभुजगं पाशमेकं त्रिशूलं कपालं खड्गहस्तं डमरुकसहितं वामहस्ते पिनाकं चन्द्रार्कं केतुमालां विकृतिसुकृतिनं सर्वयज्ञोपवीतं कालं कालान्तकारं मम भयहरं क्षेत्रपालं नमामि कपालभैरव ध्यानम् वन्दे पालं स्फटिकसदृशं कुम्भलोल्लासिवक्त्रं दिव्याकल्पैफणिमणिमयै किङ्किणीनूपुरन दिव्याकारं विशदवदनं सुप्रसन्नं द्विनेत्रं हस्ताद्यां वा दधानां त्रिशिवमणिभयं वक्रदण्डौ कपालम् भीषणभैरव ध्यानम् त्रिनेत्रं रक्तवर्णं च सर्वाभरणभूषितं कपालं शूलहस्तं च वरदाभयपाणिनम्
सव्येशूलधरं भीमं खट्वाङ्गं वामकेशवं रक्तवस्त्रपरिधानं रक्तमाल्यानुलेपनं नीलग्रीवं च सौम्यं च सर्वाभरणभूषितं नीलमेघसमाख्यां कूर्चकेशं त्रिनेत्रकं नागभूषं च रौद्रं च शिरोमालाविभूषितं नूपुरस्वनपातं च सर्पयज्ञोपवीतिनं किङ्किणीमालिकाभूषं भीमरूपं भयावहं संहारभैरवध्यानम् एकवक्त्रं त्रिनेत्रं च हस्त्यो द्वादशं तथा तमरुं चाङ्कुशं बाणं खड्गं शूलं भयान्वितं धनुर्बाणकपालं च गदाग्निं वरदं तथा वामसव्ये पार्श्वेन आयुधानां विधं तथा नीलमेघस्वरूपं तु नीलवस्त्रोत्तरीयकं कस्तूर्यादिनिलेपं च श्वेतगन्धाक्षतं तथा श्वेतार्कपुष्पमालां च त्रिकोट्यङ्गनसेवितां सर्वालङ्कारसंयुक्तां संहारं च प्रकीर्तितम् इति श्रीभैरवस्तुति निरुद्र कुरुते इति अष्टभैरव ध्यानस्तोत्रं सम्पूर्णम्। अष्टभैरव ध्यान स्तोत्र। भैरवः पूर्णरूपो हि शङ्करस्य परात्मनः मूढास्ते वै न जानन्ति मोहिता शिवमाया। ॐ शं नं गं कं शङ्खं महाकालभैरवाय नमः। ॐ श्रीभैरव्यै ॐ मं महाभैरव्यै ॐ सिंहभैरव्यै ॐ धूधूम्रूम्रभैरव्यै ॐ भीमभैरव्यै ॐ उन्मत्तभैरव्यै ॐ वं वशीकरणभैरव्यै ॐ मोहनभैरव्यै असिताङ्गोरुरुश्चण्डः क्रोधश्चोन्मत्तभैरवः कपालिभीषणश्चैव संहारश्चाष्टभैरवम् असिताङ्गभैरवध्यानम्। रक्तज्वालजटाधरं शशियुतं रक्ताङ्गतेजोमयम् अस्ते शूलकपालपाषडमरुं लोकस्य रक्षाकरं निर्वाणं शुनवाहनं त्रिनयनमानन्दकोलाहलं वन्दे भूतपिशाचनाथ वटुकं क्षेत्रस्य पालं शिवं। रुरुभैरवध्यानम्। निर्वाणं निर्विकल्पं निरूपजमलं निर्विकारं षकारं हुङ्कारं वज्रदंष्टं हुत्वहनयनं रौद्रमुन्मत्तभावं भट्कारं भक्तनागं भ्रुकुटितमुखं भैरवं शूलपाणिं वन्दे खड्गं कपालं डमरुकसहितं क्षेत्रपालं नमामि। चण्डभैरवध्यानम्। बिभ्राणं शुभ्रवर्णं द्विगुणदशभुजं पञ्चवक्त्रं त्रिनेत्रं दानं छत्रेन्दुहस्तं रजतहिममृतं शङ्खभेषस्य चापं शूलं खड्गं च बाणं डमरुकसिकतावं चिमालोक्यमालां सर्वाभितिं च दोर्भिं भुजत्किरीटं भैरवं सर्वसिद्धिं। क्रोधभैरवध्यानम्। उद्यद्भास्कररूपनिभं त्रिनयनं रक्ताङ्गरागाम्बुजं भस्माद्यं वरदं कपालमभयं शूलं दधानं करे नीलग्रीवमुदारभूषणशतं शन्तेषु मूढोज्ज्वलं बन्धुकारुणवास अस्तमभयं देवं सदा भावयेत्। उन्मत्तभैरवध्यानम्। एकं खट्वाङ्गहस्तं पुनरपि भुजगं पाशमेकं त्रिशूलं कपालं खड्गहस्तं डमरुकसहितं वामहस्ते पिनाकं चन्द्रार्कं केतुमालां विकृतिसुकृतिनं सर्वयज्ञोपवीतं कालं कालान्तकारं मम भयहरं क्षेत्रपालं नमामि। कपालभैरवध्यानम्। वन्दे पालं स्फटिकसदृशं कुम्भलोल्लासिवक्त्रं दिव्याकल्पैफणिमणिमयै किङ्किणीनूपुरन दिव्याकारं विशदवदनं सुप्रसन्नं द्विनेत्रं हस्ताद्यां वा दधानां त्रिशिवमणिभयं वक्रदण्डौ कपालम्
भीषणभैरवध्यानम् त्रिनेत्रं रक्तवर्णं च सर्वाभरणभूषितम् कपालं शूलहस्तं च वरदाभयपाणिनम् सव्ये शूलधरं भीमं खट्वाङ्गं वामकेशवं रक्तवस्त्रपरिधानं रक्तमाल्यानुलेपनं नीलग्रीवं च सौम्यं च सर्वाभरणभूषितं नीलमेघसमाख्यां कूर्चकेशं त्रिनेत्रकं नागभूषं च रौद्रं च शिरोमालाविभूषितं नूपुरस्वनपातं च सर्पयज्ञोपवीतिनं किङ्किणीमालिकाभूषं भीमरूपं भयावहं संहारभैरवध्यानम् एकवक्त्रं त्रिनेत्रं च हस्त्योद्वादशं तथा तमरुं चाङ्कुशं बालं खड्गं शूलं भयान्वितं धनुर्बाणकपालं च गदाग्निं वरदं तथा वामसव्ये तु पार्श्वेन आयुधानां विधं तथा नीलमेघस्वरूपं तु नीलवस्त्रोत्तरीयकं कस्तूर्यादिनिलेपं च श्वेतगन्धाक्षतं तथा श्वेतार्कपुष्पमालां च त्रिकोट्यङ्गनसेवितां सर्वालङ्कारसंयुक्तां संहारं च प्रकीर्तितम् इति श्रीभैरवस्तुति निरुद्रकुरुते इति अष्टभैरव ध्यानस्तोत्रं सम्पूर्णम् अष्टभैरव ध्यान स्तोत्रम् भैरवः पूर्णरूपो हि शङ्करस्य परात्मनः मूढास्ते वै न जानन्ति मोहिता शिवमाया। ओहं शं नं गं कं शङ्खं महाकालभैरवाय नमः। ॐ श्री भैरव्यै ॐ मं महाभैरव्यै ॐ सिं सिंह भैरव्यै ॐ धूधुं रुङ्र भैरव्यै ॐ भीम भैरव्यै ॐ उन्मत्त भैरव्यै ॐ वं वशीकरण भैरव्यै ॐ मोहन भैरव्यै असिताङ्गोरुरुश्चण्डः क्रोधश्चोन्मत्त भैरवः कपाली भीषणश्चैव संहारश्चाष्टभैरवम् हसिताङ्ग भैरव ध्यानम् रक्तज्वालजटाधरं शशियुतं रक्ताङ्ग तेजोमयम् हस्ते शूलकपालपाशडमरुं लोकस्य रक्षाकरं निर्वाणं शुनवाहनं त्रिनयनमानन्दकोलाहलं वन्दे भूतपिशाचनाथ वटुकं क्षेत्रस्य पालं शिवं रुरुभैरवध्यानम् निर्वाणं निर्विकल्पं निरूपजमलं निर्विकारं क्षकारं हुङ्कारं वज्रदंष्टं हुत्वहनयनं रौद्रमुन्मत्तभावं भट्कारं भक्तनागं भ्रुकुटितमुखं भैरवं शूलपाणिं वन्दे खड्गं कपालं डमरुकसहितं क्षेत्रपालं नमामि चण्डभैरवध्यानम् बिभ्राणं शुभ्रवर्णं द्विगुणदशभुजं पञ्चवक्त्रं त्रिनेत्रं दानं छत्रेन्दुहस्तं रजतहिममृतं शङ्खभेषस्य चापं शूलं खड्गं च बाणं डमरुकसिकतावञ्चिमालोक्यमालां सर्वाभितिं च दोर्भिं भुजत्किरीटं भैरवं सर्वसिद्धिं क्रोधभैरवध्यानम् उद्यद्भास्कररूपनिभं त्रिनयनं रक्ताङ्गरागाम्बुजं भस्माद्यं वरदं कपालमभयं शूलं दधानं करे नीलग्रीवमुदारभूषणशतं शन्तेषु मूढोज्ज्वलं बन्धुकारुणवास अस्तमभयं देवं सदा भावयेत् उन्मत्तभैरवध्यानम् एकं खट्वाङ्गहस्तं पुनरपि भुजगं पाशमेकं त्रिशूलं कपालं खड्गहस्तं डमरुकसहितं वामहस्ते पिनाकं चन्द्रार्कं केतुमालां विकृतिसुकृतिनं सर्वयज्ञोपवीतं कालं कालान्तकारं मम भयहरं क्षेत्रपालं नमामि कपालभैरवध्यानम् वन्दे पालं स्फटिकसदृशं कुम्भलोल्लासिवक्त्रं
दिव्याकल्पै फणिमणिमयै किङ्किणीनूपुरन दिव्याकारं विशदवदनं सुप्रसन्नं द्विनेत्रं हस्ताद्यां वा दधानां त्रिशिवमणिभयं वक्रदण्डौ कपालम् भीषणभैरवध्यानं त्रिनेत्रं रक्तवर्णं च सर्वाभरणभूषितम् कपालं शूलहस्तं च वरदाभयपाणिनम् सव्ये शूलधरं भीमं खट्वाङ्गं वामकेशवं रक्तवस्त्रपरिधानं रक्तमाल्यानुलेपनं नीलग्रीवं च सौम्यं च सर्वाभरणभूषितं नीलमेघसमाख्यां कूर्चकेशं त्रिनेत्रकं नागभूषं च रौद्रं च शिरोमाला विभूषितम् नूपुरस्वनपातं च सर्पयज्ञोपवीतिनं किङ्किणीमालिकाभूषं भीमरूपं भयावहं संहारभैरवध्यानम् एकवक्त्रं त्रिनेत्रं च हस्त्यो द्वादशं तथा डमरुं चाङ्कुशं बाणं खड्गं शूलं भयान्वितम् धनुर्बाणकपालं च गदाग्निं वरदं तथा वामसव्ये तु पार्श्वेन आयुधानां विधं तथा नीलमेघस्वरूपं तु नीलवस्त्रोत्तरीयकं कस्तूर्यादिनिलेपं च श्वेतगन्धाक्षतं तथा श्वेतार्कपुष्पमालां च त्रिकोट्यङ्गनसेवितां सर्वालङ्कारसंयुक्तां संहारं च प्रकीर्तितम् इति श्रीभैरवस्तुति निरुद्रकुरुते इति अष्टभैरव ध्यानस्तोत्रं सम्पूर्णम् अष्टभैरव ध्यान स्तोत्र। भैरवः पूर्णरूपो हि शङ्करस्य परात्मनः मूढास्ते वै न जानन्ति मोहिता शिवमाया। ॐ शं नं गं गं शङ्खं महाकालभैरवाय नमः। ॐ श्रीभैरव्यै ॐ मं महाभैरव्यै ॐ सिंहभैरव्यै ॐ धूधूम्रूम्रभैरव्यै ॐ भीमभैरव्यै ॐ उन्मत्तभैरव्यै ॐ वशीकरणभैरव्यै ॐ मोहनभैरव्यै असिताङ्गोरुरुश्चण्डः क्रोधश्चोन्मत्तभैरवः कपालिभीषणश्चैव संहारश्चाष्टभैरवम् असिताङ्गभैरवध्यानम् रक्तज्वालजटाधरं शशियुतं रक्ताङ्गतेजोमयम् अस्ते शूलकपालपाशडमरुं लोकस्य रक्षाकरं निर्वाणं शुनवाहनं त्रिनयनमानन्दकोलाहलम् वन्दे भूतपिशाचनाथ वटुकं क्षेत्रस्य पालं शिवं रुरुभैरवध्यानम् निर्वाणं निर्विकल्पं निरूपजमलं निर्विकारं षकारं हुङ्कारं वज्रदंष्टं भूत्वहनयनं रौद्रमुन्मत्तभावं भट्कारं भक्तनागं भ्रुकुटितमुखं भैरवं शूलपाणिं वन्दे खड्गं कपालं डमरुकसहितं क्षेत्रपालं नमामि चण्डभैरवध्यानम् विप्राणं शुभ्रवर्णं द्विगुणदशभुजं पञ्चवक्त्रं त्रिनेत्रं दानं छत्रेन्दुहस्तं रजतहिममृतं शङ्खभेषस्य चापं शूलं खड्गं च बाणं डमरुकसिकतावञ्चिमालोक्यमालां सर्वाभित्यं च दोर्भिं भुजत्किरीटं भैरवं सर्वसिद्धिं क्रोधभैरवध्यानम् उद्यद्भास्कररूपनिभं त्रिनयनं रक्ताङ्गरागाम्बुजं भस्माद्यं वरदं कपालमभयं शूलं दधानं करे नीलग्रीवमुदारभूषणशतं शन्तेषु मूढोज्ज्वलं बन्धुकारुणवास अस्तमभयं देवं सदा भावयेत् उन्मत्तभैरवध्यानम्
एकं खट्वाङ्गहस्तं पुनरपि भुजगं पाशमेकं त्रिशूलं कपालं खड्गहस्तं डमरुकसहितं वामहस्ते पिनाकं चन्द्रार्कं केतुमालां विकृतिसुकृतिनं सर्वयज्ञोपवीतं कालं कालान्तकारं मम भयहरं क्षेत्रपालं नमामि। कपालभैरवध्यानम्। वन्दे पालं स्फटिकसदृशं कुम्भलोल्लासिवक्त्रम् दिव्याकल्पैः किङ्किणीनूपुरन दिव्याकारं विशदवदनं सुप्रसन्नं द्विनेत्रं हस्ताद्यां वा दधानां त्रिशिवमणिभयं वक्रदण्डौ कपालम् भीषणभैरवध्यानम् त्रिनेत्रं रक्तवर्णं च सर्वाभरणभूषितम् कपालं शूलहस्तं च वरदाभयपाणिनम् सव्येशूलधरं भीमं खट्वाङ्गं वामकेशवं रक्तवस्त्रपरिधानं रक्तमाल्यानुलेपनं नीलग्रीवं च सौम्यं च सर्वाभरणभूषितं नीलमेघसमाख्यां कूर्चकेशं त्रिनेत्रकं नागभूषं च रौद्रं च शिरोमाला विभूषितं नूपुरस्वनपातं च सर्पयज्ञोपवीतिनं किङ्किणीमालिकाभूषं भीमरूपं भयावहं संहारभैरवध्यानम् एकवक्त्रं त्रिनेत्रं च हस्त्यो द्वादशं तथा डमरुं चाङ्कुशं बाणं खड्गं शूलं भयान्वितं धनुर्बाणकपालं च गदाग्निं वरदं तथा वामसव्ये पार्श्वेन आयुधानां विधं तथा नीलमेघस्वरूपं तु नीलवस्त्रोत्तरीयकं कस्तूर्यादिनिलेपं च श्वेतगन्धाक्षतं तथा श्वेतार्कपुष्पमालां च त्रिकोट्यङ्गनसेवितां सर्वालङ्कारसंयुक्तां संहारं च प्रकीर्तितम् इति श्रीभैरवस्तुति निरुद्र कुरुते इति अष्टभैरवध्यानस्तोत्रं सम्पूर्णम्। अष्टभैरवध्यानस्तोत्रम्। भैरवः पूर्णरूपो हि शङ्करस्य परात्मनः मूढास्ते वै न जानन्ति मोहिता शिवमाया। ॐ शं नं गं कं शङ्खं महाकालभैरवाय नमः। ॐ श्रीभैरव्यै ॐ मं महाभैरव्यै ॐ सिंहभैरव्यै ॐ धूधूम्रूम्रभैरव्यै ॐ भीमभैरव्यै ॐ उन्मत्तभैरव्यै ॐ वं वशीकरणभैरव्यै ॐ मोहनभैरव्यै असिताङ्गोरुरुश्चण्डः क्रोधश्चोन्मत्तभैरवः कपालिभीषणश्चैव संहारश्चाष्टभैरवम् असिताङ्गभैरवध्यानम्। रक्तज्वालजटाधरं शशियुतं रक्ताङ्गतेजोमयम् हस्ते शूलकपालपाशडमरुं लोकस्य रक्षाकरं निर्वाणं शुनवाहनं त्रिनयनमानन्दकोलाहलं वन्दे भूतपिशाचनाथ वटुकं क्षेत्रस्य पालं शिवं। रुरुभैरवध्यानम्। निर्वाणं निर्विकल्पं निरूपजमलं निर्विकारं षकारं हुङ्कारं वज्रदंष्ट्रं हुत्वहनयनं रौद्रमुन्मत्तभावं भट्कारं भक्तनागं भ्रुकुटितमुखं भैरवं शूलपाणिं वन्दे खड्गं कपालं डमरुकसहितं क्षेत्रपालं नमामि। चण्डभैरवध्यानम्। बिभ्राणं शुभ्रवर्णं द्विगुणदशभुजं पञ्चवक्त्रं त्रिनेत्रं दानं छत्रेन्दुहस्तं रजतहिममृतं शङ्खभेषस्य चापं शूलं खड्गं च बाणं डमरुकसिकतावं चिमालोक्यमालां सर्वाभितिं च दोर्भिं भुजत्किरीटं भैरवं सर्वसिद्धिं। क्रोधभैरवध्यानम्। उद्यद्भास्कररूपनिभं त्रिनयनं रक्ताङ्गरागाम्बुजं
भस्माद्यं वरदं कपालमभयं शूलं दधानं करे नीलग्रीवमुदारभूषणशतं शन्तेषु मूढोज्ज्वलम् बन्धुकारुणवास अस्तमभयं देवं सदा भावयेत् उन्मत्तभैरवध्यानम् एकं खट्वाङ्गहस्तं पुनरपि भुजगं पाशमेकं त्रिशूलं कपालं खड्गहस्तं डमरुकसहितं वामहस्ते पिनाकं चन्द्रार्कं केतुमालां विकृतिसुकृतिनं सर्वयज्ञोपवीतं कालं कालान्तकारं मम भयहरं क्षेत्रपालं नमामि कपालभैरवध्यानम् वन्दे पालं स्फटिकसदृशं कुम्भलोल्लासिवक्त्रम् दिव्याकल्पैफणिमणिमयै किङ्किणीनूपुरन दिव्याकारं विशदवदनं सुप्रसन्नं द्विनेत्रं हस्ताद्यां वा दधानां त्रिशिवमणिभयं वक्रदण्डौ कपालम् भीषणभैरवध्यानम् त्रिनेत्रं रक्तवर्णं च सर्वाभरणभूषितम् कपालं शूलहस्तं च वरदाभयपाणिनम् सव्येशूलधरं भीमं खट्वाङ्गं वामकेशवं रक्तवस्त्रपरिधानं रक्तमाल्यानुलेपनं नीलग्रीवं च सौम्यं च सर्वाभरणभूषितम् नीलमेघसमाख्यां कूर्चकेशं त्रिनेत्रकम् नागभूषं च रौद्रं च शिरोमाला विभूषितं नूपुरस्वनपातं च सर्पयज्ञोपवीतिनं किङ्किणीमालिकाभूषं भीमरूपं भयावहं संहारभैरवध्यानम् एकवक्त्रं त्रिनेत्रं च हस्त्यो द्वादशं तथा डमरुं चाङ्कुशं बाणं खड्गं शूलं भयान्वितम् धनुर्बाणकपालं च गताग्निं वरदं तथा वामसव्येतु पार्श्वेन आयुधानां विधं तथा नीलमेघस्वरूपं तु नीलवस्त्रोत्तरीयकं कस्तूर्यादिनिलेपं च श्वेतगन्धाक्षतं तथा श्वेतार्कपुष्पमालां च त्रिकोट्यङ्गनसेवितां सर्वालङ्कारसंयुक्तां संहारं च प्रकीर्तितम् इति श्रीभैरवस्तुति निरुद्रकुरुते इति अष्टभैरवध्यानस्तोत्रं सम्पूर्णम् अष्टभैरवध्यानस्तोत्रम् भैरवः पूर्णरूपो हि शङ्करस्य परात्मनः मूढास्ते वै न जानन्ति मोहिता शिवमाया ओहं शं नङ्गं तं शङ्खं महाकालभैरवाय नमः ॐ श्रीभैरव्यै ॐ मं महाभैरव्यै ॐ सिंहभैरव्यै ं धूधुम्रूम्रभैरव्यै ॐ भीमभैरव्यै ॐ उन्मत्तभैरव्यै ॐ मं वशीकरणभैरव्यै ॐ मोहनभैरव्यै असिताङ्गोरुरुश्चण्डः क्रोधश्चोन्मत्तभैरवः कपालिभीषणश्चैव संहारश्चाष्टभैरवम् हसिताङ्गभैरवध्यानम् रक्तज्वालजटाधरं शशियुतं रक्ताङ्गतेजोमयम् हस्ते शूलकपालपाशडमरुं लोकस्य रक्षाकरं निर्वाणं शुनवाहनं त्रिनयनमानन्दकोलाहलम् वन्दे भूतपिशाचनाथ वटुकं क्षेत्रस्य पालं शिवं रुरुभैरवध्यानम् निर्वाणं निर्विकल्पं निरूपजमलं निर्विकारं क्षकारं हुङ्कारं वज्रदंष्टं हुत्वहनयनं रौद्रमुन्मत्तभावं भट्कारं भक्तनागं भ्रुकुटितमुखं भैरवं शूलपाणिं वन्दे खड्गं कपालं डमरुकसहितं क्षेत्रपालं नमामि चण्डभैरवध्यानम्
बिभ्राणं शुभ्रवर्णं द्विगुणदशभुजं पञ्चवक्त्रं त्रिनेत्रं दानं छत्रेन्दुहस्तं रजतहिममृतं शङ्खभेषस्य चापं शूलं खड्गं च बाणं डमरुकसिकतावञ्चिमालोक्यमालां सर्वाभितिं च दोर्भिं भुजत्किरीटं भैरवं सर्वसिद्धिं क्रोधभैरवध्यानम् उद्यद्भास्कररूपनिभं त्रिनयनं रक्ताङ्गरागाम्बुजं भस्माद्यं वरदं कपालमभयं शूलं दधानं करे नीलग्रीवमुदारभूषणशतं शन्तेषु मूढोज्ज्वलं बन्धुकारुणवास अस्तमभयं देवं सदा भावयेत् उन्मत्तभैरवध्यानम् एकं खट्वाङ्गहस्तं पुनरपि भुजगं पाशमेकं त्रिशूलं कपालं खड्गहस्तं डमरुकसहितं वामहस्ते पिनाकं चन्द्रार्कं केतुमालां विकृतिसुकृतिनं सर्वयज्ञोपवीतं कालं कालान्तकारं मम भयहरं क्षेत्रपालं नमामि कपालभैरवध्यानम् वन्दे पालं स्फटिकसदृशं कुम्भलोल्लासिवक्त्रं दिव्याकल्पैफणिमणिमयै किङ्किणीनूपुरन दिव्याकारं विशदवदनं सुप्रसन्नं द्विनेत्रं हस्ताद्यां वा दधानां त्रिशिवमणिभयं वक्रदण्डौ कपालं भीषणभैरवध्यानम् त्रिनेत्रं रक्तवर्णं च सर्वाभरणभूषितं कपालं शूलहस्तं च वरदाभयपाणिनं सव्ये शूलधरं भीमं खट्वाङ्गं वामकेशवं रक्तवस्त्रपरिधानं रक्तमाल्यानुलेपनं नीलग्रीवं च सौम्यं च सर्वाभरणभूषितं नीलमेघसमाख्यां कूर्चकेशं त्रिनेत्रकं नागभूषं च रौद्रं च शिरोमाला विभूषितं नूपुरस्वनपातं च सर्पयज्ञोपवीतिनं किङ्किणीमालिकाभूषं भीमरूपं भयावहं संहारभैरवध्यानम् एकवक्त्रं त्रिनेत्रं च हस्त्यो द्वादशं तथा डमरुं चाङ्कुशं बाणं खड्गं शूलं भयान्वितम् धनुर्बाणकपालं च गदाग्निं वरदं तथा वामसव्ये तु पार्श्वेन आयुधानां विधं तथा नीलमेघस्वरूपं तु नीलवस्त्रोत्तरीयकं कस्तूर्यादिनिलेपं च श्वेतगन्धाक्षतं तथा श्वेतार्कपुष्पमालां च त्रिकोट्यङ्गनसेवितां सर्वालङ्कारसंयुक्तां संहारं च प्रकीर्तितम् इति श्रीभैरवस्तुति निरुद्र कुरुते इति अष्टभैरव ध्यानस्तोत्रं सम्पूर्णम् अष्टभैरव ध्यान स्तोत्र। भैरवः पूर्णरूपो हि शङ्करस्य परात्मनः मूढास्ते वै न जानन्ति मोहिता शिवमाया। ओहं शं नं गं कं शङ्खं महाकालभैरवाय नमः। ॐ श्रीभैरव्यै ॐ मं महाभैरव्यै ॐ सिंहभैरव्यै ॐ धूधूम्रूम्रभैरव्यै ॐ भीमभैरव्यै ॐ उन्मत्तभैरव्यै ॐ वशीकरणभैरव्यै ॐ मोहनभैरव्यै असिताङ्गोरुरुश्चनः क्रोधश्चोन्मत्तभैरवः कपालिभीषणश्चैव संहारश्चाष्टभैरवम् असिताङ्गभैरवध्यानम् रक्तज्वालजटाधरं शशियुतं रक्ताङ्गतेजोमयम् अस्ते शूलकपालपाशडमरुं लोकस्य रक्षाकरं निर्वाणं शुनवाहनं त्रिनयनमानन्दकोलाहलम् वन्दे भूतपिशाचनाथ वटुकं क्षेत्रस्य पालं शिवं रुरुभैरवध्यानम् निर्वाणं निर्विकल्पं निरूपजमलं निर्विकारं क्षकारं
हुङ्कारं वज्रदंष्टं भूत्वहनयनं रौद्रमुन्मत्तभावं भट्कारं भक्तनागं भ्रुकुटितमुखं भैरवं शूलपाणिं वन्दे खड्गं कपालं डमरुकसहितं क्षेत्रपालं नमामि चण्डभैरवध्यानम् बिभ्राणं शुभ्रवर्णं द्विगुणदशभुजं पञ्चवक्त्रं त्रिनेत्रं दानं छत्रेन्दुहस्तं रजतहिममृतं शङ्खभेषस्य चापं शूलं खड्गं च बाणं डमरुकसिकतावञ्चिमालोक्यमालां सर्वाभितिं च दोर्भिं भुजत्किरीटं भैरवं सर्वसिद्धिं क्रोधभैरवध्यानम् उद्यद्भास्कररूपनिभं त्रिनयनं रक्ताङ्गरागाम्बुजं भस्माद्यं वरदं कपालमभयं शूलं दधानं करे नीलग्रीवमुदारभूषणशतं शन्तेषु मूढोज्ज्वलं बन्धुकारुणवास अस्तमभयं देवं सदा भावयेत् उन्मत्तभैरवध्यानम् एकं खट्वाङ्गहस्तं पुनरतिभुजगं पाशमेकं त्रिशूलं कपालं खड्गहस्तं डमरुकसहितं वामहस्ते पिनाकं चन्द्रार्कं केतुमालां विकृतिसुकृतिनं सर्वयज्ञोपवीतं कालं कालान्तकारं मम भयहरं क्षेत्रपालं नमामि कपालभैरवध्यानम् वन्दे पालं स्फटिकसदृशं कुम्भलोल्लासिवक्त्रं दिव्याकल्पैफणिमणिमयै किङ्किणीनूपुरन दिव्याकारं विशदवदनं सुप्रसन्नं द्विनेत्रं हस्ताद्यां वा दधानां त्रिशिवमणिभयं वक्रदण्डौ कपालम् भीषणभैरवध्यानम् त्रिनेत्रं रक्तवर्णं च सर्वाभरणभूषितं कपालं शूलहस्तं च वरदाभयपाणिनं सव्येशूलधरं भीमं खट्वाङ्गं वामकेशवं रक्तवस्त्रपरिधानं रक्तमाल्यानुलेपनं नीलग्रीवं च सौम्यं च सर्वाभरणभूषितं नीलमेघसमाख्यां कूर्चकेशं त्रिनेत्रकं नागभूषं च रौद्रं च शिरोमाला विभूषितं नूपुरस्वनपातं च सर्पयज्ञोपवीतिनं किङ्किणीमालिकाभूषं भीमरूपं भयावहं संहारभैरवध्यानम् एकवक्त्रं त्रिनेत्रं च हस्त्योद्वादशं तथा डमरुं चाङ्कुशं बाणं खड्गं शूलं भयान्वितं धनुर्बाणकपालं च गदाग्निं वरदं तथा वामसव्येतु पार्श्वेन आयुधानां विधं तथा नीलमेघस्वरूपं तु नीलवस्त्रोत्तरीयकं कस्तूर्यादिनिलेपं च श्वेतगन्धाक्षतं तथा श्वेतार्कपुष्पमालां च त्रिकोट्यङ्गनसेवितां सर्वालङ्कारसंयुक्तां संहारं च प्रकीर्तितम् इति श्रीभैरवस्तुति निरुद्र कुरुते इति अष्टभैरवध्यानस्तोत्रं सम्पूर्णम्। ओ